वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभस्श्रीश्च नभस्य श्रीस्वरस्यारस्य मालिनी अम्बादुलानिरन्त्रिच्छा भ्रमन्ति मेघयन्तिका वर्षयन्ति चिपुनिका वारिधारा च सम्मताः वर्षर्तुर्द्वादश प्रोक्ता शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणानि एव वेष्टिता ऐर्धराखिला नदीनदप्रवाहश्च प्रवहन्ति च वेगतः सरांसु कलुषाम्भूनि रागिचित्तसमानि सा वसन्ति देवा सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च येर्देव्यर्धं समर्पिताः ते गणानि वसन्त्यत्र सविशालाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्त शरदृतुरनामयः इषुलक्ष्मीरुर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यशालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वान् ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृपा सहस्रीश्च सहस्यश्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यशालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णशालः सम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटीतु मध्ये कदम्बवाटीतु पुष्पपल्लवशोभिता कदम्बमधिराधाराः प्रवर्तन्ते सहस्रशः पीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथः सम्प्रोक्त शैशिरुत्तुर्महोदयः तपस्श्रीश्च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमाना सहिताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्नमहानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्गसः परिवारिताः स्वर्णशालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयसालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचितद्रुमाः वनभुः पक्षिणश्चैव रत्नवर्णजलानि च मण्डपस्तम्भा सरांसि कमलानि च प्राकारे तत्र यद्यस्मात् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नशालादिषु प्रभो तेजसा स्यालक्षगुणः पूर्वशाला परो नृपा।